वैद्येश्वर प्रभो प्रातःकालोऽयमासन्नो जागृहि श्रीमहेश्वर उत्तिष्ठ करुणासिन्धो वैद्यनाथ गदातुरं जगदे लोकसुधा सुखी सुखीकुरु मातस्तुषारगिरिनन्दिनि चन्द्रचूडवा माङ्गवासिनि शिवे श्रुतपालनोल्के उत्तिष्ठ देवि जगद कुशलं कुरुष्व मृत्युञ्जय प्रियतमे तव सुप्रभात तव सुप्रभातमचलेन्द्रकन्यके नवविद्रुमाभकमनीयविग्रहे भवरोगहन्त्रि भुवनाम्बिके जगद्गुरुवैद्यनाथ दयिते दया निधे ब्राह्माह्वय शिवतमोऽयमुपैति याम शङ्घारवेण भगवंस्तव सेवकोऽसौ नित्यप्रबुद्धमपि बोधयतीश्वर कारस्करेश्वर विभो तव सुप्रभातम् आदित्यमण्डलमयामृत हेमकुम्भमादाय हे धिषगधीश हे। विभादलक्ष्मी आयात्यसौ त्वदभिषेकविधिं विधातुम् कारस्करेश्वरविभो तव सुप्रभातम् एते विहङ्गमवराश्च विहाय निद्रा शाखाश्रिता शिवकरं तव नामजलं प्रेमार्द्रकूजलनिषेणमुदा जपन्ति कारस्करेश्वर विभो तव सुप्रभात ब्रह्मादयो दिविशद विग्रह विलोकन बद्धतृष्णा ताराच्छलेन सुरवर्त्मिनि सम्मिळन्ति कारस्करेश्वर विभो षष्ठं दिनं सवितृवारयुतं यदा स्यात् तस्मिन् विशिष्य सकलार्कदिनेष्वपि त्वा दृष्टं जना सुबहवोऽप्युपयान्ति भक्त्या कारस्करेश्वरविभो तव सुप्रभादिव्यतीर्थपरिमज्जनधूतपापा धृत्वा विभूतिमिहते विधृतार्द्रवस्त्रा तिष्ठन्ति साञ्जलिकर पुरतस्तवेश कारस्करेश्वर विभो तव सुप्रभातम् स्वामीं सदा शिवमहेश्वर वैद्यनाथा सोमार्थचूड बहुरोगनिपीडितान्न पाहित्यमी सविनयं मुहुरर्थयन्ते कारस्करेश्वरविभो तव सुप्रभातम् कुष्ठादिभीकरमहामय पीड्यमानां त्यक्तान् भिषक्तिरखिलैर्मनुजान्भिशार्तान् त्वल्सेवयाशु कुरुषे हि विमुक्तरोगान् कारस्करेश्वर विभो तव सुप्रभातम् उत्खाटिते तदनुदेव भवल्कवाडे दृष्ट्वा भवन्तमयि नेत्रमनोभिरामम् भक्तव्रजा परमनिर्वृतिमाप्नुवन्ति

कारस्करेश्वर विभो तव सुप्रभा नम्रार्तिभञ्जननिरञ्जनचन्द्रमौले सन्मानसाम्बुजमधुव्रतमञ्जुमूर्ते गौरी विनायक गुहार्ययुदाखिलात्मन् कारस्करेश्वर विभो तव सुप्रभात मोहान्धकारीननाथक्ति नागपाणे भोगीन्द्रभूषण महेश्वर मङ्गणात्मन् मारान्तयन प्रणतार्तिहारिन् कारस्करेश्वरविभो तव सुप्रभा भक्तप्रिय प्रमधनाथ पुरप्रमाधिं स्वर्गापवर्गद गदार्तिहरार्तबन्धो गौरीपदे पशुपते शिवकृत्तिवास कारस्करेश्वर विभो तव सुप्रभा रिपो श्रितिकण्ठलोकमङ्गल्यगायक मघान्दक मन्मधारे हे रम्बतात मिहिरेन्दुशिखि कारस्करेश्वर विभो तव सुप्रभातम् वन्दारुकल्पकतरो वृषभेन्द्रवाह हरस्मरारे नारायणप्रिय ना न ना मज्जलमोक्षदायि ना कारस्करेश्वर विभो तव सुप्रभातम् तेजोमयान्धकनिषूदन साधुलोकचेतोऽम्बुजालय कृपालय शूलपाणे गौरीशघण्डपरशो भुवनेश कारस्करेश्वर विभो तव सुप्रभातम् रुद्रशङ्कर शरण्य निजाश्रितोग्रदारिद्र्यरोगशमनोत्सुख चित्सुखात्मन् भूरि प्रभाव परमेश्वर पूर्णधामन् कारस्करेश्वर विभो तव सुप्रभातम् परिपावन कामादिदोषरहितामलचित्तयोगिस्तोमोपगीतपरिपावनदिव्यकीर्ते वा माङ्गशोभिनिजदार कारस्करेश्वर विभो तव सुप्रभातम् रक्षाकर त्रिजगदामृड वामदेवलक्ष्मीपतिस्तु दग्दवरप्रदाय भूतेशभर्ग भवभीदिहराष्टमूर्ते कारस्करेश्वर विभो तव सुप्रभातम् कन्दैकदन्दपरिशोभितपार्श्व विश्वसन्तापसंहरणदक्ष महोक्षगेतो। कन्दर्पदर्पहर चिल्पुरुषाप्रमेय कारस्करेश्वर विभो तव सुप्रभातम् दग्धकलुषा सनकदयोपि सानन्दमीश्वर सदा दधते कारस्करेश्वर विभो तव सुप्रभात शार्दूलचर्म वसनेश्वर विश्वसाक्षिन् मृत्युञ्जय प्रणतपालनलोलशूलिन् श्रीव्योमकेश गरणाशन भूतिभूष कारस्करेश्वर विभो तव सुप्रभातम् मित्र सुपवित्रचरित्र कृत्तदक्षाध्वराद्वय समस्तगुरो परात्मन् सचिल् सुखात्मक परापर वैद्यनाध कारस्करेश्वर विभो सुप्रभातम् श्री प्रणमतां चरचलपधारिं क्लेशापनोदनपटो धृतनीलचेल श्रीशेष नन्दनविभोक्तव सुप्रभात ु शङ्खधवणामलदिव्यमूर्तिं गङ्गाधरं भुजगकुण्डलमिन्दुमौलिम् मन्दस्मितार्द्रवदनं भुवनेश्वरं त्वां वन्दामहे वरधमादिमवैद्यनाथम् कालेक्षणाग्निशलभायित चूतबाणं हाला कालाहलाङ्कितगणं भुजगेन्द्रहारम् ज्ञानात्मकं मृगकुठारवराभयोऽद्यल्पयाणी प्रभो भिषगधीश भजे भवन् वैयाघ्रचर्मवसनं गिरिजा विराजसौव्याङ्कदेशमखिलार्चितपादपद्मम् योगीन्द्रहृत्कमलभृङ्गमशेष श्रीवैद्यनाथमनिशं शरणं प्रपत्त्ये श्रीवैद्यनाथमनिशं शरणं आद्याय नित्यनिरवत्य गुणार्णवाय कार्त्यायनी वदनपद्मदिवाकराय मृत्युञ्जयाय भवरोगभिषग्वराय रुद्राय नित्यसुखदायाय नमः शिवाय प्रज्ञानरूप भगवन् भिषगीश प्रज्ञेन नष्टनयनेन मयाधुनेयं पद्याबलिर्विरचिता हवद प्रसदाल् प्रीत्यै तवास्तु परमेश्वरवन्दनं ते नित्यानम् म्ने निखिल दुरितसंहार दक्षैक नाम्ने भक्ताभीष्टप्रदात्रे जगदुदय परित्राणदाशैककर्त्रे दङ्गाय किरण भणिश्रेणिभूषाय भूमे वैद्याधीशाय कारस्कर मृत्युजेत्रे नमो वैद्या वीपिन जुशे ये ये